दुर्गा शरणागतिस्तोत्रम्। दुर्ज्ञेयां वै दुष्टसम्मर्दिनीं तां दुष्कृत्यादिप्राप्तिनाशां परेशां दुर्गात्राणां दुर्गुणानेकनाशां दुर्गां देवी शरणमहं प्रपद्ये। गीर्वाणेशीं गोजयप्राप्तितत्त्वां वेदाधारां गीतसारां गिरिस्तां लीलालोलां सर्वगोत्रप्रभूतां दुर्गां देवीं शरणमहं प्रपद्ये। देवीं दिव्यानन्ददानप्रदानां दिव्यां मूर्तिं धैर्यदां देविकां तां देवैर्वन्दां दीनदारिद्र्यनाशां दुर्गां देवी शरणमहं प्रपद्ये। वीणानादप्रेयसीं वाद्यमुख्यैः गीतां वाणीरूपिकां वाङ्मयाख्यां वेदादौ तां सर्वदा यां स्तुवन्ति दुर्गां देवी शरणमहं प्रपद्ये। शास्त्रारण्ये मुख्यदक्षैर्विवर्ण्यां शिक्षेशानीं शस्त्रविद्याप्रगल्भां सर्वैशूरैर्नन्दनीयां शरण्यां दुर्गां देवीं शरणमहं प्रपद्ये। रागप्रज्ञां रागरूपामरागां दीक्षारूपां दक्षिणां दीर्घकेशीं रम्यां प्रीतिप्राप्यमानां रसज्ञां दुर्गां देवीं शरणमहं प्रपद्ये। नानारत्नैर्युक्तसम्यक्किरीटां निस्त्रैगुण्यां निर्गुणां निर्विकल्पां नीतानन्दां सर्वनादात्मिकां तां दुर्गां देवीं शरणमहं प्रपद्ये। मन्त्रेशाणीं मत्तमातङ्गसंस्थां मातङ्गीं मां चण्डचामुण्डहस्तां माहेशानीं मङ्गलां वै मनोज्ञां दुर्गां देवीं शरणमहं प्रपद्ये। हंसात्मानीं हर्षकोटिप्रदानां हा हा हू हू सेवितां हासिनीं तां हिंसाध्वंसां हस्तिनीं व्यक्तरूपां दुर्गां देवीं शरणमहं प्रपद्ये। प्राज्ञाविज्ञां भक्तलोकप्रियैकां प्रातस्मर्यां प्रोल्लसत्सम्पत्संसप्तपद्मां प्राणाधारप्रेरिकां तां प्रसिद्धां दुर्गां देवीं शरणमहं प्रपद्ये। पद्माकारां पद्मनेत्रां पवित्रां माशापूर्णां पाशहस्तां सुपर्वां पूर्णां पातालादिसंस्थां सुरेच्छां दुर्गां देवीं शरणमहं प्रपद्ये। यागे मुख्यां देयसम्पत्प्रदात्री मक्रूरां तां क्रूरबुद्धिप्रणाशां ध्येयां धर्मां दामिनीं दुस्थितां तां दुर्गां देवीं शरणमहं प्रपद्ये।